स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। प्रसादसुवा मरुता वृष्णे मातर सुभर्यवानो विदधे पूजगमय्याः अग्निर्जिह्वा मनावासुरा सोनो विश्वे नो देवा अवसागमन्निहं भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः पञ्च जनामदर्शि जातामदिर्थानः सर्वा विगतस्वगुणसमना असता अध्यवोचरधिवक्ता प्रथम दिव्यभीकट ऐषा जग्योदयोधन्य धरातिः पराशुभा असो यस्ताम्रो अरुण उत भद्रो सुमङ्गलः ये चैनग्नो अभितो दिक्पुष्पता सहस्रवेकाग्नो अहेडैमहे असो यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा आदि स्नानादिशिन नदहार्यस्रहुलो मुढयातिनहम्। नमस्तो नीलग्रीवाय सहस्राक्षाय यमोरुषि असो यो अश्वसत्तानु अन्तेभ्यो करन्नमः। प्रमोचो धन्वनस्ताम्र अरुण उतबभ्रु सुमङ्गलः ये चैनग्नो रुद्रा अभितो दिक्षुश्रता सहस्रवेखाग्नो अहिडैमहे। ॐ शान्तिः।